अथ मातङ्गी त्रैलोक्य मङ्गलकवचम्। श्रीदेवी उवाच साधु साधु महादेव कथयस्य सुरेश्वर मातङ्गी कवचं दिव्यं सर्वसिद्धिकरं नृणाम्। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि मातङ्गी कवचं शुभं गोपनीयं महादेवी मौनी जापं समाचरेत्। विनियोगः ओम अस्य श्री मातंगी कवचस्य श्री दक्षिणामूर्ति ऋषिः विराट छन्दः श्री मातंगी देवता चतुर्वर्ग सिद्धये पाठे विनियोगः ऋष्यादिन्यासः श्री दक्षिणामूर्ति ऋषये नमः शिरसि विराट छन्दसे नमः मुखे श्री मातंगी देवतायै नमः हृदि चतुर्वर्ग सिद्धये जपे विनियोगाय नमः सर्वांगे इति ऋषादिन्यासः। मूलकवचस्तोत्रम्। ओम शिरो मातङ्गिनी पातु भुवनेश्वरी तु चक्षुषी तोडलाकर्णयुगलं त्रिपुरा वदनं मम। पातु कण्ठे महामाया यदि महेश्वरी तथा त्रिपुष्पा पार्श्वर्योः पातु गुदे कामेश्वरी मम। उरुद्धये तथा चण्डी जङ्गयोश्च हरप्रिया महामाया पादयुग्मे सर्वाङ्गेषु कुलेश्वरी। अङ्गं प्रत्यङ्गं चैव सदा रक्षतु वैष्णवी ब्रह्मरन्ध्रे सदा रक्षेन् मातङ्गी नाम संस्थिता। रक्षो नित्यं ललाटे स महापिशाचि नीति च नेत्रयोः सुमुखी रक्षेत् देवी रक्षतु नासिकाम्। महापिशाचिनी पायान्मुखे रक्षतु सर्वदा लज्जा रक्षतु मां दन्ताचौष्टौ समार्जनीकराम्। चिबुके कण्ठदेशे च टकारतृतीयं पुनः सविसर्गं महादेवी हृदयं पातु सर्वदा। नाभिं रक्षतु मां लोला कालिकावतु लोचने उदरे पातु चामुण्डा लिङ्गे कात्यायिनी तथा। उग्रतारा गुदे पातु पादौ रक्षतु चाम्बिका भुजौ रक्षतु शर्वाणि हृदयं चण्डभूषणा। जिह्नायां मातृका रक्षोत् पूर्वे रक्षतु पुष्टिका विजया दक्षिणे पातु मेधा रक्षतु वरुणे। नैऋत्ये सुदया रक्षेत् वायव्यां पातु लक्ष्मणा ऐशान्यां रक्षेन्मां देवी मातङ्गी शुभकारिणी। रक्षेत् सुरेशी चाग्नेय्यां बगला पातु चोत्तरे ऊर्ध्वं पातु महादेवी देवानां हितकारिणी। पाताले पातु मां नित्यं वशिनी विश्वरूपिणी प्रणवं च तमो माया कामबीजं च कूर्चकम्। मातङ्गिनी गेतुतास्रं वह्निजायावतिर्मनुः सा द्वौकादशवर्णास सर्वत्र पातु मां सदा। ओम ह्रीं क्लीं ह्रीं मातङ्गिन्यै फट् स्वाहा फलश्रुतिः इति ते कथितं देवे गुह्यात् गुह्यतरं परं त्रैलोक्यमङ्गलं नाम कवचं देवदुर्लभम्। य इदं प्रपटे नित्यं जायते सम्पदालयं परमैश्वर्यम् अतुलं प्राप्नुयान् नात्र संशयः। गुरुमभ्यर्च्च विधिवत् कवचं प्रपठेद्यति ऐश्वर्यं सुकवित्वं च वाक्सिद्धिं लभते ध्रुवं। नित्यं तस्य तु मातङ्गी महिला मङ्गलं चरेत् ब्रह्मा विष्णुश्च रुद्रश्च ये देवाः सुरसत्तमाः। ब्रह्मराक्षसवेताला ग्राहाद्या भूतजातः तं दृष्ट्वा साधकं देवी लज्जायुक्त्या भवन्ति ते। कवचं धारयेद्यस्तु सर्वसिद्धिं लभेत् ध्रुवं राजानोऽपि च दासा स्युः षट्कर्माणि च साधयेत्। सिद्धो भवति सर्वत्र किमन्यैर्बहु भाषितैः इदं कवचम् अज्ञात्वा मातङ्गीयो भजेन्नरः। अल्पायुर्निध्वर्नो मूर्खे भवत्येव न संशयः गुरो भक्ति सदा कार्या कवचे च दृढा मतिः। तस्मै मातङ्गिनी देवी सर्वसिद्धिं प्रयच्छति इति
नन्दावर्ते उत्तरकाण्डे त्वरितफलदायिनी मातङ्गिनी कवचं समाप्तम्।